ఓం శ్రీ గురుభ్యో నమ గురువాష్టకం ఈ స్తోత్రాన్ని ఎవరైతే చదువుతారో వింటారో వినిపిస్తారో వారికి కొన్ని కోట్ల జన్మల పుణ్యఫలం ఈ గురువాష్టకం వల్ల గురు అనుగ్రహం కలుగుతుంది గురు అనుగ్రహం ఉంటే సాధించలేనిది ఏదీ లేదు గురువాష్టకాన్ని నిత్యం భక్తి శ్రద్ధలతో పఠించిన వారికి శత్రుబాధలు గ్రహబాధలు ఈతిబాధలు తొలగిపోతాయి శాంతి ఆరోగ్యం ఐశ్వర్యం ప్రాప్తిస్తాయి ఈ గురువాష్టకాన్ని ప్రాతకాలంలో పఠించిన వారికి అతి శీఘ్రంగా గురు అనుగ్రహం కలుగుతుంది ఓం శ్రీ గురుభ్యో నమః శరీరం సురూపం తావాళత్రం ఏషారు చిత్రం ధనం మేరుతుల్యం మనశ్చైన లగ్నం గురోరం కృపద్మే ततः किं ततः किं ततः किं ततः धनं पुत्रपौत्रादि सर्वं गृहम्बां दवः सर्वमेतद्धिजातम् मनश्चेन लग्नं गुरोरङ्घपद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यम् सुपद्यम् करोति मनसै न लग्नम् गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्या स्वदेशेषु धन्यः सदा चारवृत्तेषु मत्तो न चान्यः मनश्चैन लग्नम् गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् क्षमामण्डले सदा सेवितम् यस्य पादारविन्दम् मनश्चैन गुरोरं गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् इषो मे गतम् करे प्रसादात् गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् न भोगो न योगेन वाजिराज न कान्तामुखेनैव वित्तेषु चित्तम् मनस्यैन लग्नं गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वा स्वस्य गेहे कार्ये न देहे मनोवर्तते मे त्वनर्घ्ये मनश्चेन लग्नम् गुरोरङ्पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकम् यः पठेत् पुण्यदेहि